प्रधानमन्त्रिणः मोदिनः भव्यं स्वागतम्। अद्य गुरुवयूरकृष्णा प्रयार राममन्दिरयोः पूजां समाचरेत्। 4,000 कोटितः अपि अधिकमूल्यानां प्रमुखाधारभूतसंरचनानां परियोजनात्रयम् उद्घाटयेत्। सहैव प्रधानमन्त्री तत्र भाजपादलस्य शक्तिकेन्द्रप्रभारिणाम् उपवेशनमपि सम्बोधयेत्। अयोध्याधाम्नि रामलला इत्येतस्य मूर्तेः अद्य मन्दिरपरिसरे प्रवेशः, मूर्तेः परिसरभ्रमणम् अपि कारयिष्यते। यज्ञमण्डपे विधास्यन्ते अनुष्ठानानि। दिल्लीं समेत्य उत्तरभारते शीतप्रकोपः। प्रचण्डनिहारकारणात् विमान रेलसेवाः दुष्प्रभाविताः। आगामिनं प्रायः दिनचतुष्टयं यावत् समानस्थितेः एव सम्भावना। पाकिस्तानस्य बलूचिस्ताने आतंकी संघटनस्य जैशुल अदल इत्येतस्य शरणस्थलेषु ईरानदेशेन कृतं वायवीयम् आक्रमणं। बालकद्वयस्य मृत्युः, 3 जनाः च व्रणिताः। पाकिस्तानेन विनिन्दितम् आक्रमणम्। कतर फ्रांसयोः मध्यस्थतायां बन्धकान् समेत्य गाजा स्थलाय मानवीय सहायता प्रदानाय इस्राइल हमास मध्ये सन्धिः। राफाह इति सीमायां गमनात् प्राक् कतर देशात् मिस्रदेशं प्रति प्रेषयिष्यते सहायता। अपि च स्पर्धात्रयस्य 20-20 क्रिकेट श्रृंखलायाः अन्तिमे द्वन्द्वे अद्य भारत अफगानिस्तान मध्ये भवेत् स्पर्धा। बेंगलुरु स्थिते चिन्नास्वामी क्रीडाङ्गणे विजयभावं सन्धार्य खेलिष्यति भारतम्। अभिवादय, अहमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी केरल यात्रायां गतः अस्ति, यत्र अद्य प्रातःकाले प्रधानमन्त्री गुरुवयूरकृष्णा मन्दिरे अथ त्रिप्रयार श्रीराममन्दिरे पूजामपि अनुष्ठीयात्। प्रधानमन्त्री तत्र कोच्चिनगरे 4,000 कोटितः अपि अधिकमूल्यानां प्रमुखाधारभूत संरचनानां परियोजनात्रयम् उद्घाटनं समाचरेत्। परियोजनासु पोताश्रय, पोत परिवहन, जलमार्ग सम्बद्धाः महत्वपूर्णाः सन्ति। तत्रैव प्रधानमन्त्री कोच्चि स्थलस्य पुथु वैपिन् इत्यत्र LPG इत्येतस्य आयात स्थात्रस्य अपि उद्घाटयेत्। सहैव प्रधानमन्त्री तत्र भाजपादलस्य शक्तिकेन्द्र प्रभारिणाम् उपवेशनम् अपि सम्बोधयेत्। तावत् गतदिने केरलयात्रायां सम्प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः भव्यं स्वागतम् अभवत्। तदीयाभिनन्दनाय मार्गेषु महाजनसागरः दृष्टिं गतः। जनाः जय श्रीराम, भारतमातुः जयेन सममेव मोदी मोदी इति उद्घोषणं समाचरितवन्तः। मार्गम् उभयतः स्थिताः जनाः नरेन्द्र मोदिने पुष्पवर्षां समाचरितवन्तः। NACIN इत्यस्य परिसरस्य शुभारम्भसमारोहं सम्बोधयन् प्रधानमन्त्री देशे करसंशोधनस्य उल्लेखम् अकरोत्। प्रधानमन्त्री उक्तवान् यत् प्रशासनस्य प्रयासेन देशस्य साधुजनानां लाभः अभवत्। छूट थी, हमने 2 लाख से बढ़कर के सीमा 7 लाख रुपए तक पहुंचा दी। 2014 के बाद से हमारी सरकार ने टैक्स में जो छूट दी है, जो रिफॉर्म किए हैं, उससे देशवासियों को करीब करीब 2.5 लाख करोड़ रुपए टैक्स की बचत हुई है।
प्रधानमंत्री लेपाक्षी ग्रामस्य वीरभद्रमन्दिरे पूजनयोः स्वकीयं सौभाग्यम् इति उक्तवान्। प्रधानमन्त्री उक्तवान् यत् सः श्री रामजन्मभूमि मन्दिरस्य प्राणप्रतिष्ठा कार्यक्रमात् पूर्वमेव 11 दिवसस्य विशिष्टम् अनुष्ठानं कुर्वन् अस्ति। अस्मिन् समये सः वीरभद्रमन्दिरे भगवतः आशीर्वादं प्राप्य धन्योऽस्ति। मंदिर में मुझे रंगनाथा रामायण सुनने का अवसर मिला। मैंने वहां भक्तों के साथ भजन कीर्तन में भी हिस्सा लिया। मान्यता का है कि यहीं पास में भगवान श्री राम का जटायु से संवाद हुआ था। आप जानते हैं कि अयोध्या में श्री राम के भव्य मंदिर में प्राण प्रतिष्ठा से पूर्व मेरा 11 दिन का व्रत अनुष्ठान चल रहा है। ऐसी पुण्य अवधि में यहां ईश्वर से साक्षात आशीर्वाद पाकर मैं धन्य हो गया। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी लेपाक्षी ग्रामस्य वीरभद्रमन्दिरे पूजाविधिना पूजाम् अकरोत्। अयोध्यायां भव्यं रामजन्मभूमिः मन्दिरस्य प्राणप्रतिष्ठा समारोहात् 6 दिनात् पूर्वं प्रधानमन्त्रिणः एषा यात्रा महत्वपूर्णा अस्ति। लेपाक्षी ग्रामस्य रामायणे विशिष्टं स्थानम् अस्ति। कथ्यते यत् माता सीतायाः हरणं कृत्वा गच्छन्तः रावणस्य मार्गम् अवरोद्धुं जटायुः प्रयासम् अकरोत्। व्रणितः भूत्वा सः तत्र अपतत्। जटायुः मृत्युः समये रामम् उक्तवान् यत् माता सीतां रावणः दक्षिणदिशां प्रति अनयत्। अनन्तरं भगवान् रामः तस्मै मोक्षम् अयच्छत्। प्रधानमन्त्री लेपाक्षी स्थानस्य वीरभद्र मन्दिरे रामकथा सम्बद्धाः प्रस्तुतीः अपश्यत्। अयोध्या स्थिते श्रीराम मन्दिरे रामलला इत्येतस्य भगवतः बालस्वरूपस्य प्राणप्रतिष्ठायै अनुष्ठानं विधीयमानम् अस्ति। अद्य अनुष्ठानस्य द्वितीयं दिनमस्ति। अद्य प्रभृति रामजन्मभूमि परिसरे अनुष्ठानं विधास्यते। अद्य रामलला इत्येतस्य मूर्तेः मन्दिर परिसरे प्रवेशं कारयिष्यते। मूर्तेः परिसर भ्रमणम् अपि कारयिष्यते। ततः अनन्तरं मन्दिर परिसरे स्थापिते यज्ञमण्डपे अनुष्ठानं समारप्स्यते। तावत् अनुष्ठानस्य प्रथमे गते दिवसे समाचरिते प्रायश्चित् पूजावधौ भगवतः बालस्वरूपेण रामलला इत्यनेन क्षमा याचना कृतं गता। ततः च कर्मकुटीति पूजन प्रक्रिया समाचरिता। एतत् पूजनानन्तरम् एव मन्दिरेण सम्बद्धाः अथ प्राणप्रतिष्ठा सम्बद्धाः कार्यक्रमाः समारब्धाः। मेघालय यात्रायां गता राष्ट्रपति पदासीना द्रौपदी मुर्मुः गतदिने मेघालयस्य माओफलांग स्थले दृश्यश्रव्य तन्त्रमाध्यमेन मार्गद्वयस्य उद्घाटनं कृतवती। सममेव राष्ट्रपतिवर्या तत्र ग्रामद्वयस्य पर्यटकावासगृहाणाम् आधारशिलां स्थापितवती। अत्रान्तरे राष्ट्रपतिः तुरास्थलस्य बाल्जेक् विमानपत्तनस्थले राज्यस्य विभिन्नेषु भागेषु समागतैः स्वयं सहायता समूहानां सदस्यैः उद्यमिभिः अथ कृषकैः समं संवादं समाचरितवती अथ स्वयं सहायता समूह सदस्यान् सम्बोधितवती। स्वीये संबोधने राष्ट्रपतिवर्या उक्तवती यत् साम्प्रतम् अग्रे वर्धमानमस्ति भारतम् अथ महिलाः भारतस्य विकासे महत्वपूर्णां भूमिकां निभालयन्ति।
दुनिया के लोग भारत को देखते रहेंगे। ये काम करने के लिए हम सबका सहयोग जरूरी है, महिलाओं का भी। अपने आप को कभी कभी कहते हैं हम तो अनपढ़ है, हम तो कुछ नहीं जानते, ऐसे नहीं है। आगे बढ़ने के लिए पढ़ा लिखा केवल एकमात्र माध्यम नहीं है। आप आगे बढ़ सकते हैं, हर हाल में आगे बढ़ने के लिए आप लोगों का सहयोग गवर्नमेंट कर रहे हैं। इसीलिए आप भी उस सुविधा का आप लीजिए, उस सुविधा लीजिए, सुविधा के बारे में जानिए और लीजिए और आगे बढ़िए। उपराष्ट्रपति जगदीप धनखडः राजस्थान विधानसभायाः नवनिर्वाचित सदस्यानां प्रबोधन कार्यक्रमे सम्मिलितः अभवत्। सदस्यान् सम्बोधयन् उपराष्ट्रपतिः सदनम् एकपरिवाररूपेण चालयितुम् उपदेशम् अयच्छत्। सम्बोधनसमये संविधानस्य महत्त्वोपरि चर्चां कुर्वन् उपराष्ट्रपतिः उक्तवान् यत् भारतीयसंविधानम् अस्माकं 5,000 वर्षेभ्यः रिक्तस्य प्रतीकम् अस्ति। दिल्लीं समेत्य उत्तरभारते शीतप्रकोपः प्रवर्धमानः अस्ति। प्रचण्डनिहारकारणात् विमान रेल सेवाः दुष्प्रभाविताः जाताः। ऋतुविज्ञानविभागेन आगामिनं प्रायः दिनचतुष्टयं यावत् समानस्थितेः एव सम्भावना प्रकटिता अस्ति। कतर फ्रांसयोः मध्यस्थायां बन्धकान् समेत्य गाजास्थलाय मानवीय सहायता प्रदानाय इस्राएल हमास मध्ये सन्धिः सञ्जाता अस्ति। एतदनु राफाल इति सीमायां गमनात् प्राक् सहायता कतरदेशात् मिस्रदेशं प्रति प्रेषयिष्यते। स्पर्धात्रयस्य 20-20 क्रिकेट श्रृंखलायाः अन्तिमे द्वन्द्वे अद्य भारत अफगानिस्तान मध्ये स्पर्धा भविष्यति। बेंगलुरु स्थिते चिन्नास्वामी इति क्रीडाङ्गणे समायोक्ष्यमाणे द्वन्द्वे भारतं विजयभावं सन्धार्य खेलिष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।